अस्तु, हितेश महोदय प्रथमश्लोकं वदति वा? आम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। जयश्री भगिनी द्वितीयं श्लोकम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। सम्यक्। दिनेश महोदय तृतीयं श्लोकम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। शैलश्री भगिनी चतुर्थं श्लोकम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। सम्यक्। सो तर्हि तत्र गतसप्ताहे वर्गस्य अन्ते वयं नूतन प्रत्ययद्वयं तत्र कृत् प्रत्ययद्वयं एकरीत्या ज्ञातवन्तः इत्युक्ते रूपाणि न ज्ञातवन्तः। तथा तव्यत् अनियर् इति तत्र प्रत्ययद्वयं भवति इति। गम् इति धातुः, गच्छति इति तत्र क्रियापदं। तत्र तव्यत् इति योजयामश्चेत् गन्तव्यम् इति भवति। अनियर् योजयामश्चेत् गमनीयम् इति भवति। यथा तवतु प्रत्ययः भवति गतवान्, गतवती, गतवत् इति त्रिषु लिङ्गेषु अपि, तथा गन्तव्यम् अपि इत्युक्ते गन्तव्य तव्यत् प्रत्ययान्तरूपाणि विशेषणत्वेन भवन्ति, त्रिषु लिङ्गेषु अपि भवन्ति। यथा गन्तव्यः, गन्तव्या, गन्तव्यम् इति। तथैव गमनीयः, गमनीया, गमनीयम् इति रूपाणि भवन्ति। रूपाणि तत्र किं सूचयन्ति तद् इदानीं पश्यामः। यथा भवन्तः प्रायः तत्र अस्माकं तत्र करपत्रेषु दृष्टवन्तः। अत्र प्रथमं शेर् करोमि, शेर् कृत्वा दर्शयामि। प्रायः एतदेव स्यात्। द्रष्टुं शक्नुवन्ति वा? आं महोदय। तर्हि अत्र कृतमेव अस्ति। अस्तु अस्तु, इदानीं तु द्रष्टुं शक्नुवन्ति एव। सो वयं तु तत्र प्रयोगविषये ज्ञातवन्तः। कर्तरि प्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः इति प्रयोगत्रयं। प्रति प्रयोगं तत्र लक्षणानि कानि इति ज्ञातवन्तः। कर्तरि प्रयोगे, कर्मणि प्रयोगे च लक्षणत्रयं भवति। भावे प्रयोगे तु लक्षणद्वयमेव भवति। यथा तत्र कर्मपदं न भवति तदर्थमेव तस्मिन् विषये तत्र किं वदामि, प्रसक्तिः अथवा तस्मिन् विषये तत्र किमपि न सूच्यते। आहत्य 8 लक्षणानि। अभ्यासं कुर्वन्तु इति उक्तवान्। भवन्तः कृतवन्तः वा? आं महोदय। तत्र अभ्यासः इत्युक्ते अहम् उक्तवान् आसम्, तत्र पञ्चक्रियापदानि पेज् 5 तः अस्माकं प्राथमिक अभ्यास तत्र वर्गस्य, प्राथमिकसम्भाषणवर्गस्य 5 क्रियापदानि पेज् 6 तः स्वीकृत्य प्रतिक्रिया तत्रापि किं कुर्वन्तु इति उक्तवान् आसम्। आरम्भे तत्र कानिचन आरम्भे तु केवलं कर्मणि प्रयोगः इति उक्तवान् आसम्, परन्तु इदानीं तु वयं भावे प्रयोगविषये अपि जानीमः। तदर्थमेव कानिचन क्रियापदानि सकर्मकधातूनां, यथा गच्छति, पश्यति इत्यादीनां कानिचन क्रियापदानि
अकर्मकधातूनां यथा हसति, रोदिति, उपविशति, भवति इत्यादि। तद् स्वीकृत्य अहम् उक्तवान् आसम्, प्रथमं तु वर्तमानकाले तत्र कुर्वन्तु। तत्रापि अहम् उक्तवान् आसम्, कर्तृपदं तत्र द्विवचने भवतु, कर्मणि प्रयोगविषये उक्तवान् आसम्। कर्मपदं कर्तृपदं द्विवचने भवतु, कर्मपदं कर्तृपदं द्विवचने, कर्मपदं बहुवचने भवतु। तदा भवन्तः लट् लकारे कर्तरिप्रयोगे कुर्वन्ति, अनन्तरं कालपरिवर्तनं तत्र भूतकाले तस्य परिवर्तनं कुर्वन्ति, अनन्तरं प्रयोगपरिवर्तनं यथावत् यथा अपेक्षितं तथा कुर्वन्तु इति उक्तवान् आसम्। कृतवन्तः वा? मीन् न स्मरामि, भावे प्रयोगविषये अपि अहम् उक्तवान् वा न वा इति। इदानीं किमर्थमित्युक्ते गतसप्ताहे किम् उक्तवान्, तत्पूर्वतनसप्ताहे किम् उक्तवान् इति न स्मरामि, तदर्थमेव। परन्तु एकवारं भवन्तः कर्मणि प्रयोगविषये तथा वाक्यस्य परिवर्तनं कृतवन्तः सन्ति, प्रयोगपरिवर्तनं, तर्हि भावे प्रयोगस्य एकरीत्या पीस् आफ् केक् भवेत्। किमर्थमित्युक्ते तत्र कर्मपदमेव नास्ति, अनन्तरं तत्र क्रियापदं सर्वदा प्रथमपुरुषे एकवचने एव भवति। तत्र उदाहरणं बालकाः भवन्ति इति, तत्र उदाहरणवाक्यं बालकैः किं भवति वाक्यं किं महोदय? बालकाः भवन्ति इति वाक्यं। बालकैः भूयते खलु? बालकैः भूयते, तावदेव। बालकैः भूयते। सो तत्र भूयते इति प्रथमपुरुषे एकवचने भवति। तत्र कर्मपदं नास्ति। तत्र बालकः कुत्र भवन्ति? बालकाः गृहे भवन्ति, बालकाः शालायां भवन्ति, तत्पदं तथैव तिष्ठति। बालकाः बालकैः गृहे भूयते, बालकैः शालायां भूयते इति। इत्युक्ते अन्यानि पदानि यानि भवन्ति, यथा अहं पूर्वम् उक्तवान्, चाय्, मसाला चाय्, तो अत्र तु अन्यानि पदानि सर्वाणि कुत्र भवन्ति? गृहे भवन्ति। तत्र गृहे इति तद् तत्र न इत्युक्ते मूलवाक्यम् इति यद् वदामः तत्र तद् न अपेक्षितं। तद् पदं तथैव तिष्ठति, कर्तरिप्रयोगे अपि तथैव तिष्ठति, तस्य परिवर्तनं न भवति। भावे प्रयोगे अपि तथैव तिष्ठति। बालकाः गृहे भवन्ति, बालकैः गृहे भूयते इति। तदर्थमेव वयं किं कुर्मः, यदा तथा वाक्यं भवति, वाक्यम् एवं भवेत्, उत्तमाः बालकाः शालायाः पञ्चमी आगत्य गृहपाठं कृत्वा गृहे भवन्ति इति। बालकाः शालायाः आगत्य गृहपाठं कृत्वा गृहे भवन्ति इति। तत्र अन्ततो गत्वा तत्र मूलं वाक्यमस्ति बालकाः भवन्ति इति। अन्यानि पदानि यानि सन्ति, शालायाः आगत्य गृहपाठं कृत्वा गृहे, एतत् सर्वम् आर्द्रकं अथवा एला इत्यादिकं वयं मसाला चाय् मध्ये योजयामः किल, तथा। सो तद् वयं निष्कासयामः। मूलं वाक्यं भवति बालकाः भवन्ति तत्र कर्तरिप्रयोगे। भावे प्रयोगे बालकैः भूयते, अनन्तरम् अन्यानि पदानि तत्र योजयामः। बालकैः गृहपाठं कृत्वा गृहे भूयते, तावदेव। अवगतम्? एवमेव कर्मणि प्रयोगे अपि तत्र तु केवलं कर्मपदम् इति
एकं एक्स्ट्रा अधिकं तत्र भवति तावदेव। उदाहरणं बालकाः गृहम् आगच्छन्ति इति तत्र उदाहरणं। बालकैः गृहम् आगम्यते इति। अन्यानि पदानि तत्र भवन्ति। बालकाः शालायाः 7 अन्यैः मित्रैः सह कोलाहलं कुर्वन्तः, वयं न पठितवन्तः कुर्वन्तः इति भवतु नाम, गृहम् आगच्छन्ति इति। तत्रापि पदत्रयमेव तत्र मूलवाक्ये भवति। बालकाः गृहम् आगच्छन्ति, अन्यत् सर्वं शालायाः अन्यैः मित्रैः सह कोलाहलं कुर्वन्तः किमपि तत्र। तदनन्तरं योजयामः। बालकैः शालायाः अनन्तरं शालायाः अनन्तरम् इत्युक्ते तत्र षष्ठी, शालायाः पञ्चमी, शालायाः अन्यैः मित्रैः सह गृहम् आगम्य। अवगतम्? अनन्तरं वर्तमानकाले तथा परिवर्तनं, लङ्लकारे भूतकाले आगम्यते इति अस्ति, वर्धते अवर्धता इति अस्ति। सो आगम्यते तत्र आ इति उपसर्गः, तत्र किञ्चित् जागरूकतया तत्र परिवर्तनं करणीयं भवति। तत्र किं करणीयमस्ति? प्रथमम् उपसर्गः अस्ति चेत् उपसर्गः ततः निष्कासनीयः। तेन किं भवति? गम्यते इति भवति। गम्यते वर्धते अवर्धत अगम्यता इति भवति, अगम्यता इति। पुनः आनय, दीर्घः आकारः प्लस् ह्रस्वः अकारः, तत्र तु आ इत्येव भवति, आगम्यता इति भवति। तत्र बालकैः गृहम् आगम्यता इति भवति। अवगच्छन्ति? आम् न? वाक्यानि करणीयानि अभ्यासरूपेण। वाक्यं न कुर्वन्ति, अत्र आगत्य हरिकथा कालक्षेपः तथा भवति चेत् कोऽपि उपयोगः नास्ति। अभ्यासः करणीयः। अस्तु, इदानीं वयम् अग्रे सरामः। तथा कर्तरि कर्मणि भावे प्रयोगपरिवर्तनं वयं तु केवलं लट् लकारे लङ् लकारे कृतवन्तः, परन्तु कोष्ठके अन्यानि रूपाणि तत्र सन्ति, भविष्यत्कालरूपाणि सन्ति, लोट् लकारस्य रूपाणि सन्ति, विधिलिङ्ग् रूपाणि सन्ति। केवलं भवद्भिः तत् स्वीकरणीयं, तत्र योजनीयं तावदेव। अवगतं? फैण्ड् एण्ड् रीप्लेस् तावदेव, अन्यत् किमपि नास्ति तत्र। उदाहरणं बालकः शालायाः आगच्छेत् इति अस्ति। बालकः शालायाः बालकः गृहम् आगच्छेत् इति वयं प्रथमं सुलभं यत् भवति तत् कुर्मः, अनन्तरम् अन्यानि पदानि योजयामः। बालकः गृहम् आगच्छेत् इति अस्ति। तर्हि तत्र वयं तदेव बालकः गृहम् आगच्छति इति लट् लकारे, विधिलिङ्ग् लकारे परिवर्तनं कुर्मश्चेत् बालकः गृहम् आगच्छेत् इति भवति। लट् लकारे यद् वाक्यमस्ति तस्य प्रयोगपरिवर्तनं कुर्मश्चेत् वदन्तु। बालकः गृहम् आगच्छति इति लट् लकारे अस्ति। इदानीं प्रयोगपरिवर्तनं कुर्वन्तु। बालकेन एकवचने अस्ति, बालकेन आगमनीयं। तव्यत् अनीय नाम अनन्तरं तव्यत् अनीय नास्ति, केवलं कर्मणि क्रियापदं आगम्यते। गृहम् आगम्यते, बालकेन गृहम् आगम्यते तावदेव। इदानीं बालकः
गृहपाठं करोति इति अस्ति। बालकः गृहपाठं करोति। तत्र करोति इति लट्लकारे अस्ति। तत्र विधिलिङ्गरूपं योजयामः, किं भवति? बालकः गृहपाठं कुर्वते कुर्यात् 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 इति भवति। कुर्यात् इति अस्तु वा? सो बालकः गृहपाठं करोति, बालकः गृहपाठं कुर्यात्। इदानीं वयं तदेव स्वीकृत्य परिवर्तनं कुर्मः। तेन किं भवति? बालकेन लट्लकारे कर्मणि प्रयोगे लट्लकारे वाक्यं किम्? बालकेन गृहपाठं क्रियते गृहपाठः इति पुल्लिङ्गशब्दः रामः। प्रथमं गृहपाठः क्रियते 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 कुरुते कुरुते न, क्रियते क्रियते कुरुते इति तत्र तु कर्तरिप्रयोगः, कर्मणि प्रयोगः आवश्यकः किल? उभयपदी अस्ति। उभयपदी भवति चेत् करोति कुरुते इति अस्ति, आत्मनेपदी रूपं कुरुते इति, तद् आवश्यकम्। अत्र तु क्रियते इति आवश्यकम्। सो बालकेन गृहपाठः पुल्लिङ्गशब्दः क्रियते इति। इदानीं तदेव वयं विधिलिङ्ग् वदामः, किं भवति? बालकेन गृहपाठः वर्धते वर्धेत क्रियेत तावदेव। should we go back? तत्र क्रियेत। इदानीं भवन्तः तत्र एतद् यत् अपेक्षितमस्ति, यत्र उदाहरणं करोति क्रुधातोः वृद् धातोः इत्यादीनां धातूनां रूपाणि तत्र सन्ति किल? भवन्तः प्रिण्ट् औट् स्वीकृतवन्तः वा, अथवा इतोपि भवन्तः फोन् मध्ये लैपटॉप मध्ये एव पश्यन्ति वा, अथवा अन्यत् किमपि भवताम् ऐप् अस्ति अष्टाध्यायी इत्यादि ऐप् तत्र पश्यन्ति वा? प्रिण्ट् औट् स्वीकुर्वन्तु। सत्यं तत्र किं वदामः, पेपर् प्रिण्टिङ्ग् किमर्थं वयं तत्र किं वदामः, निसर्गस्य हानिः सत्यं, परन्तु कदाचित् एतादृश काम्प्रमैस् करणीयं भवति। पठनार्थम् अत्र भवति चेत् सुलभं भवति, झटिति वयं वक्तुं शक्नुमः। पुनः तत्र पुस्तके अस्ति, यूट्यूब् मध्ये अस्ति, तत्र अस्ति अत्र अस्ति, उपयोगः नास्ति। तदर्थमेव सुभाषितं पुस्तकस्था तु या विद्या इति। यूट्यूब् मध्ये यद् विद्या या विद्या अस्ति सा विद्या काले काले समुत्पन्ने न आगच्छति, लाभः नास्ति तस्य। प्रिण्ट् औट् स्वीकुर्वन्तु। ऐ मीन् सर्वस्य पुटस्य प्रिण्ट् औट् न आवश्यकं, यद् अपेक्षितम्। उदाहरणं रूपाणि सन्ति, किमर्थम् इत्युक्ते रूपाणि अपि सर्वाणि रूपाणि न आवश्यकानि। गच्छति तस्य रूपाणि, वर्धते तस्य रूपाणि, तत् पर्याप्तं। तेन भवन्तः अन्यानि रूपाणि वक्तुं शक्नुवन्ति। कदाचित् अत्र तत्र किं वदामः, परिवर्तनं स्यात्। तेन क्रियापदकोष्ठकमस्ति अथवा धातुकोशः भवति, तत्र दृष्ट्वा वयं वक्तुं शक्नुमः। आम्, I'm not asking you to print the whole 50 whatever the number of pages तत्र सन्ति। यद् आवश्यकं, यस्य तत्र हार्ड् कापी अस्माकं पुरतः भवति, तेन लाभः अस्ति अस्माकं कृते। तस्य प्रिण्ट् औट् भवन्तः स्वीकुर्वन्तु, तत्र योजयन्तु, अस्तु वा? आवश्यकम् इदानीं। नो चेत् भवन्तः सर्वदा तद्वा एतद्वा तत् पश्यामि एवं पश्यामि इति भवन्तः तत्रैव समययापनं भवति भवताम्। अस्तु, तर्हि पुनः बालकेन गृहपाठः क्रियते क्षम्यतां लट्लकारे, विधिलिङ्ग् लकारे तदेव बालकेन गृहपाठः क्रियेत इति भवति। तदेव अक्रियत इति तत्र
किं वदामः लङ्लकारे भवति। एवमेव भवन्तः अन्येषु लकारेषु रूपाणि कथं भवन्ति इति ज्ञात्वा वर्धते तस्य रूपाणि स्वीकृत्य टेम्प्लेट् रूपेण एवं कुर्वन्तु। अवगतम्? इदानीम् अत्र वयम् एकं वाक्यम् उक्तवन्तः। बालकः गृहपाठं करोति, बालकः गृहपाठं कुर्यात् इति उक्तवन्तः। बालकः गृहपाठं करोति, बालकः गृहपाठं कुर्यात्। अत्र कः प्रयोगः? विधिलिङ्ग्। कः प्रयोगः? भावे प्रयोगः। कर्मणि प्रयोगः। कुर्यात्। कर्तरि प्रयोगः। कर्तरि किं लक्षणानि कानि? भवन्तः वर्गे सन्ति वा अथवा मल्टिटास्किङ्ग् कुर्वन्तः सन्ति वा? पुनः शृण्वन्तु। बालकः गृहपाठं करोति। कः प्रयोगः? कर्तरि प्रयोगः। बालकः गृहपाठं कुर्यात्, विधिलिङ्ग् तावदेव। तत्र लट् लकारे अस्ति, विधिलिङ्ग् तत्र योजितवन्तः। कर्तरि प्रयोगः एव किल? आम्। अनन्तरं प्रयोगपरिवर्तनं कृतवन्तः। प्रयोगपरिवर्तनं कथं कृतवन्तः? बालकः गृहपाठं करोति, तत्र प्रयोगपरिवर्तनं कुर्वन्तु। बालकेन गृहपाठः क्रियते क्रियते इति लट्लकारे भवति। क्रियते इति लट्लकारे। तदेव इदानीं विधिलिङ्ग् कर्मणि विधिलिङ्ग् वाक्यं विधिलिङ्ग् रूपं स्वीकृत्य वाक्यं वदामः। बालकेन गृहपाठः क्रियेत इति भवति। आम्, अवगच्छन्ति? ह्रस्व क्रियेत ह्रस्व अस्ति वा? क्रियेत न, तत्र अहं किम् उक्तवान् स्मरामि इदानीं। मया दोषयुक्तं रूपम् उक्तं वा इति न जानामि। क्रियते क्रि इकारः ईन ह्रस्व इकारः सत्यम्। ई नास्ति, ई। शैलश्रीः नास्ति। अनन्तरं तत्र कर्मणि प्रयोगे विधिलिङ्ग् लकारे वाक्यं बालकेन गृहपाठः क्रियेत इति। क्रियेत इत्युक्ते सः कुर्यात् तथा भवति। अवगतम्? इदानीं यत् वाक्यम् अहम् उक्तवान्, बालकेन गृहपाठः क्रियेत इति विधिलिङ्ग् रूपं कर्मणि प्रयोगः तत्र अस्ति किल? तदेव वाक्यं वयं किञ्चित् भिन्नप्रकारेण वक्तुं शक्नुमः, यत्र क्रियापदस्य आवश्यकता न भवति। क्रियापदं नाम विधिलिङ्ग् क्रियापदं, तत्र क्रियेत इति तस्य आवश्यकता न भवति। कथं वदामः? तत्र तव्यत् अनीय प्रत्ययोः तत्र उपयोगः भवति। उदाहरणं क्रियेत इति अस्ति। बालकेन गृहपाठः करणीयः, गृहपाठः करणीयः अथवा कर्तव्यः। तव्यत् इत्युक्ते कर्तव्यः, करणीयः इत्युक्ते तद्। परन्तु तत्र क्रियापदं नास्ति, तत्र क्रियापदस्य अर्थं ददाति। विधिलिङ्ग् रूपं यदस्ति तस्य अर्थं एतत् ददाति, यत् किं कर्तव्यः करणीयः इति। तद् क्रियापदं किम् अस्ति इति क्रियापदं। बालकेन गृहपाठः कर्तव्यः अस्ति। बालकेन गृहपाठः करणीयः अस्ति। वयं तत्र अस्ति इति न वदामः, केवलं गृहपाठः करणीयः, गृहपाठः कर्तव्यः इति वदामः। बालकेन गृहपाठः कर्तव्यः, बालकेन गृहपाठः करणीयः। अवगच्छन्ति वा यत् वदामि? सो तव्यत् अनीय इत्युक्ते कर्मणि
कर्मण्यर्थे भवति। अवगतम्? कर्मण्यर्थे कुत्र भवति? यत्र तत्र धातुः, मूलधातुः सकर्मकः धातुः। सः धातुः सकर्मकः नास्ति, अकर्मकः भवति, तर्हि कर्मण्यर्थे न भवति। कस्मिन् अर्थे भवति? भावे, तस्मिन् अर्थे भवति। तत्र किं भवति? उदाहरणं बालकः भवति इति क्रियावाक्यं। बालकः भवति, बालकः भवति इति अस्ति। तदेव वाक्यं भवन्तः विधिलिङ्ग् रूपं योजयित्वा वदन्तु। केवलं लकार परिवर्तनं कुर्वन्तु। कर्तरिप्रयोगः एव, केवलं लकार परिवर्तनं। लट् लकारतः विधिलिङ्ग् लकारः। वदन्तु। बालकः भवेत् भवेत् भवेत्, बालकः भवेत् इति। बालकः भवेत्। इदानीं बालकः भवति इति वाक्यमस्ति लट् लकारे। कः कर्तरिप्रयोगः। इदानीं तत्र प्रयोगपरिवर्तनं कुर्वन्तु। इत्युक्ते कर्तरिप्रयोगतः भवति इति क्रियापदं, भू इति धातुः अकर्मकः, तदर्थमेव कर्मणि प्रयोगः न भवति, भावे प्रयोगः भवति। प्रयोगपरिवर्तनं कुर्वन्तु। बालकः भवति, बालकेन भूयते बालकेन भूयते इति अस्ति। इदानीं तत्रैव भवन्तः इदानीं विधिलिङ्ग् तत्र भूयते इति तत्र लट् लकारस्य रूपं, तस्य विधिलिङ्ग् रूपं तत्र योजयन्तु। बालकेन भवितव्यं। भगिनी, तव्यत् न विधिलिङ्ग् रूपं, विधिलिङ्ग् रूपं। ओके, भवेत्। भूयात् भूयेत, वर्धेत। भवन्तः किं वर्धते, वर्धेत, तदेव। तत्र एकारः गेट् शिफ्टेड्। वर्धते, तकारस्य उपरि अस्ति एकारः। इदानीं किं भवति? गेट् शिफ्टेड्, किञ्चित् पूर्वम् आगच्छति। वर्धते, वर्धेत, क्रियते, क्रियेत, भूयते, भूयेत, तावदेव। बहु सुलभम्। एकरीत्या तत्र किं वदामि, कर्मणि रूपम् अथवा भावे रूपं लट् लकारस्य लङ् लकारस्य अनन्तरं विधिलिङ्ग् लकारस्य च रूपाणि बहु सुलभानि। उदाहरणं भूयते, तत्र किं भवति? भूयते, भूयते, ये अस्ति किल तद् यकारस्य अनन्तरम् आगच्छति, भूयेत इति भवति। इदानीं लङ् लकारे किं भवति? नास्ति, एकारः नास्ति, अभूयत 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 इति अस्ति। सो तत्र इत्युक्ते ये गच्छति, परन्तु आगच्छति, आरम्भे आगच्छति। अभूयत, क्रियते, क्रियेत, अक्रियत, तथा। वर्धते, वर्धेत, अवर्धत, तदेव टेम्प्लेट् अस्ति अस्माकं। वर्धते, वर्धेत, अवर्धत। लट् लकारे, विधिलिङ्ग् लकारे, लङ् लकारे। सर्वे यत् वदामि, यु आर् फालोयिङ्ग् मी? गेटिङ्ग् लास्ट्? तत्र वर्धते जानन्ति वा? लट् लकारे। वर्धेत इति विधिलिङ्ग् लकारे, अस्तु वा? अनन्तरं अवर्धत इति लङ् लकारे। विधिलिङ्ग् अहं न स्मरामि किम् उक्तवान् इति। सो वर्धते वर्तमानकाले लट् लकारे, वर्धेत विधिलिङ्ग् लकारे तत्र, अनन्तरम् अवर्धत लङ् लकारे भूतकाले। अवगच्छन्ति? इदानीं भवन्तः किं कुर्वन्तु? शीघ्रं तत्र पेज् अस्माकं L1 हैण्ड् औट् तः 5
क्रियापदानि पेज् 5 तः पञ्चक्रियापदानि पेज् 6 तः तत्र मिक्स् एण्ड् मैच इत्युक्ते कानिचन क्रियापदानि सकर्मकधातूनां कानिचन क्रियापदानि अकर्मकधातूनां स्वीकृत्य तत्र कर्मपदम् अथवा अन्यान् पदान् मा योजयन् केवलं पदद्वयस्य एव वाक्यम् अस्तु वा पदद्वयस्य एव वाक्यं कथम् उदाहरणं बालकः गच्छति बालकः भवति बालकः रोदिति अथवा हसति यत् सुलभं तत् रोदिति प्रायः किञ्चित् रूपं न जानीमः त्यजन्तु हसति तथा धावति तादृश क्रियापदानि स्वीकुर्वन्तु पदद्वयस्य अवगतं पञ्चक्रियापदानि पेज् 1 तः पेज् 5 तः पञ्चक्रियापदानि पेज् 6 तः किञ्चित् 4 वा 5 वा किमपि पञ्च क्रियापदानि सकर्मकधातूनां पञ्च अकर्मकधातूनां भवन्तः लट् लकारे वाक्यं कुर्वन्तु कर्तरिप्रयोगे प्रयोगपरिवर्तनं कुर्वन्तु तदेव वाक्यं स्वीकुर्वन्तु विधिलिङ्ग् लकारे किं भवति इति परिवर्तनं कुर्वन्तु तस्य पुनः कर्मणि अथवा भावे यथा योग्यं कुर्वन्तु अवगतं सो 5 + 5 इत्युक्ते 10 तत्र क्रियापदानि लट् लकारे तद् भवतः वचनं भवतां भवन्तः किमपि योजयन्तु एकवचनं योजयन्ति वा द्विवचनं योजयन्ति भवताम् इच्छानुसारं 10 वाक्यानि लट् लकारे कर्तरिप्रयोगे तस्यैव विधिलिङ्ग् 10 वाक्यानि लकारे परिवर्तनम् अनन्तरं प्रयोगपरिवर्तनं यथा योग्यं कर्मणि अथवा भावे आहत्य कति अभवन् 10 + 10 + 10 + 10 40 वाक्यानि केवलं पदद्वयस्य एव अनन्तरम् इच्छन्ति चेत् एक कर्तृपदम् एकमेव भवतु बालकः बालकः पुरुषः पुरुषः किमपि तथा रमेशः रामः किमपि एकमेव कर्तृपदं स्वीकुर्वन्तु तेन डिटो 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 कर्तुं शक्नुवन्ति इदानीं कालिफोर्निया मध्ये 6:48 अस्ति 7 o'clock अस्तु वा 40 वाक्यानि कुर्वन्तु शिवमहोदय लट् लकारे एकं वाक्यं वदतु प्रथमं तु क्रियापदं किम् इति वदतु वाक्यं वदतु पठति बालकः पठति बालकः पठति पर्याप्तम् अस्तु ज्योति भगिनी भवती बालकः पठति इति अस्ति लकारपरिवर्तनं करोतु विधिलिङ्ग् लकारे बालकः पठेत् सारणीकर् महोदय बालकः पठेत् इति अस्ति तस्य प्रयोगपरिवर्तनं करोतु बालकः पठेत् इति अस्ति प्रयोगपरिवर्तनं बालकेन पठ्येत विधिलिङ्ग् ओके बालकेन पठ्येत देवशीष इदानीं पुनः लकार परिवर्तनं करोतु विधिलिङ्ग् अस्ति ततः वर्तमानकाले किं भवति रामेण बालकेन पठ्यते उत्तमं बालकेन पठ्यते चक्रमहोदय इदानीं भवान् किं करोतु बालकेन पठ्यते इति अस्ति अस्तु भवान् किं करोतु तत्र विधिलिङ्ग् लकारः बालकेन पठ्येत तत्र बालकेन तव्यत् योजयतु बालकेन पठनीयं तव्यत् पठितव्यं पठनीयम् इति किम् इति भवति चेत् तर्हि तदनुगुणं तत्र लिङ्गपरिवर्तनं भवति उदाहरणं पुस्तकं तत्र नपुंसकलिङ्गे एव भवति ग्रन्थः पठितव्यः पठनीयः भगवद्गीता
पठनीया पठितव्या। पठितव्या इति भवति। अस्तु सम्यक्। हा सो तर्हि तत्र हितेश महोदय भवतः वाक्यं किम्? इदानीं यथा शिवमहोदय उक्तवान् लट्लकारे एकं वाक्यं वदतु। बालकः श्लोकं लिखति। बालकः लिखति, श्लोकं मास्तु, इदानीम् उक्तवन्तः पदद्वयमिति उक्तवन्तः। हा दिनेश महोदय तस्य वाक्यस्य प्रयोगपरिवर्तनं करोतु। बालकः लिखेत्। प्रयोगपरिवर्तनं बालकः लिखति प्रयोगपरिवर्तनं। बालकेन लिखते लिख्यते लिख्यते लिख्यते। हाँ बालकः लिखति इति क्रिया वाक्यं। सबिहा भगिनी तदेव वाक्यं विधिलिङ्ग् लकारे सूचयतु, वदतु। लिखेत्। बालकः लिखेत्। लिखेत्। हाँ माया भगिनी बालकः लिखेत् तदेव वाक्यं तस्य प्रयोगपरिवर्तनं करोतु। बालकेन लिखेत। लिख्येत यकारः आवश्यकः कर्मणि प्रयोगे। लिख्येत। ऑल ऑफ यू भावे रूपं कर्मणि रूपम् अथवा भावे रूपं तत्र यकारः श्रूयते प्रथमं, द्वितीयं आत्मनेपदी रूपवत् भवति। वेरी टू इम्पार्टेण्ट् तत्र आवश्यकं लक्षणद्वयं तत्र। यकारः अस्ति, द्वितीयं भवति, आत्मनेपदी रूपवत् भवति। अस्तु वा? भगिनी पुनः वदतु माया भगिनी भवत्याः कर्मणि प्रयोगे। बालकेन लिख्येत। बालकेन लिख्येत। जयश्री भगिनी तत्र लिख्येत इति क्रियापदमस्ति, विधिलिङ्ग् क्रियापदं। तस्य स्थाने तव्यत् रूपं योजयतु। लेखितव्यं। हा बालकेन लेखितव्यम् अथवा लेखनीयम् इति अनीयत् तत्र। हा किं लेखनीयं? श्लोकः लेखनीयः, ग्रन्थ अथवा गीतं लेखनीयं लेखितव्यम्, अथवा कथा लेखनीया अथवा लेखितव्या तथा। अस्तु सम्यक्। दीप्ति भगिनी लट् लकारे एकं वाक्यम्। इदानीं तत्र भावे इत्युक्ते अकर्मकधातूनां क्रियापदं भवति। गणेशः भवति। गणेशः भवति। नीरज महोदय तस्य वाक्यस्य प्रयोगपरिवर्तनम् इत्युक्ते भावे प्रयोगे वाक्यं किं भवति? गणेशः भूयते। गणेशेन भूयते महोदय। गणेशेन भूयते। गणेशेन भूयते। गणेशेन भूयते। शैलश्री भगिनी तत्र गणेशः भवति इति अस्ति, तदेव भवति लकारपरिवर्तनं करोतु। गणेशः भवति इति क्रियावाक्यं विधिलिङ्ग् लकारं तत्र योजयित्वा वाक्यं वदतु। गणेशः भवेत्। गणेशः भवेत्। वसन्त गणेशः भवेत् इति अस्ति, तद् स्वीकृत्य तत्र प्रयोगपरिवर्तनं नाम कर्तरि प्रयोगे वाक्यम् अस्ति, भावे प्रयोगे वाक्यं कथं भवति वदतु। गणेशः गणेशेन भूयते। अहं किम् उक्तवन्तः वयं? एकारः कुत्र भवति? विधिलिङ्ग् लकारे भावे भूयेत। भूयेत। शिफ्ट् भवति। भूयते इत्युक्ते वर्तमानकालः। भूयेत इति तत्र विधिलिङ्ग् लकारः। अस्तु चन्दा भगिनी पुनः अकर्मकधातूनाम् एकं क्रियापदं स्वीकृत्य एकं वाक्यं वदतु लट् लकारे। कर्मक हाँ अहम् अकर्मक न कृतवती। करणीयमासीत्। किमर्थम्? अहं हसामि। अस्तु अहम् हसामि मास्तु, अहङ्कारः मास्तु।
बालकः Okay. हसति Okay. सा हसति। सा हसति। सा हसति। अस्तु, विमला भगिनी, सा हसति। इदानीं तत्र भवती तस्य एव प्रयोगपरिवर्तनं करोतु। सा हसति कर्तरि प्रयोगः, भावे प्रयोगे वाक्यं किम्? विमला भगिनी म्यूट् मध्ये अस्ति भवती। तेन हस्यते। बालकेन हस्यते। सम्यक्। कुन्मर, बालकः हसति, तत्र लकार परिवर्तनं करोतु। लट् लकारे अस्ति, विधिलिङ्ग् लकारं योजयतु। कुन्मर म्यूट् मध्ये अस्ति। महोदय, बालकः हसेत्। बालकः हसेत्। कृष्ण महोदय, बालकः हसेत् इति कर्तरि प्रयोगे अस्ति, विधिलिङ्ग् लकारे विधिलिङ्ग् लकारस्य क्रियापदं तत्र अस्ति। इदानीं प्रयोगपरिवर्तनं करोतु। कर्तरि प्रयोगे अस्ति वाक्यं, भावे प्रयोगे वाक्यं कथं भवति? बालकेन हसेत्। यकारः आवश्यकः किल? हस्येत। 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 अवगतं? कर्मणि अनन्तरं भावे च तत्र रूपाणि भवन्ति चेत् यकारः आवश्यकः। द्वितीयम् आत्मनेपदी रूपवत् भवति, तद् आवश्यकम्। अवगतवन्तः किल? इदानीम् एतदेव बहु सुलभम्। एकः प्रश्नः अस्ति महोदय, यदि धातु गायति अस्ति तत् किं करणीयं? गायेत। तत्र तु गी इति धातुः, गीयेत इति भवति। तत्र पिबति पा इति धातुः, परन्तु पीयेत इति भवति। धन्यवादः। अस्तु महोदय, अहं विधिलिङ्ग् किं सूचयति इति अहम् अस्पष्टम् अस्ति। सो विधिलिङ्ग् इत्युक्ते अत्र लोट् लकारः आज्ञाप्रार्थनादिषु इति वदामः। यदा भवन्तः किञ्चित् अग्रे पठन्ति तदा अवगच्छन्ति लोट् विधिलिङ्ग् समानं तत्र इति। परन्तु इदानीम् अस्मिन् स्तरे वयं किं चिन्तयामः? लोट् लकारः इत्युक्ते आज्ञा अथवा प्रार्थना, तस्मिन् सन्दर्भे लोट् लकारस्य प्रयोगः। विधिलिङ्ग् इत्युक्ते तत्र विध्यर्थे, विधिः विध्यर्थे इत्युक्ते तत्र गृहे पतिः भवति वा भगिनी? जयश्री भगिनी, पतिः अस्ति वा? अस्ति। सो पतिं वदति भवान् करोतु इति। विधिः। तेन तत् करणीयमेव कार्यं। यत् कार्यं पत्न्यः पतिं सूचयन्ति तद् विधिः, करणीयमिति, शासनम् इव। विध्यर्थे विधिलिङ्ग्। तथैव सम्भावनार्थे भवती तु वदति करोतु इति, सः करोति वा न जानीमः, सम्भावना अपि सम्भावनार्थे। उदाहरणं वयं वदामः बालकं, हे बालक भवान् गृहपाठं कुर्यात् इति। सः करोति वा न जानीमः, कुर्यात्। तथा उदाहरणं भवन्तः यत्र सन्ति इदानीं न जानामि, तत्र वृष्टिः कदाचित् ते वदन्ति किल, सः मीटरालजिस्ट् जनः किं वदति, ओ वृष्टिः भवेत्, न सः अपि न जानाति भवति वा न वा इति। तो संभावनार्थे, विध्यर्थे संभावनार्थे च विधिलिङ्ग्। आज्ञा प्रार्थनादिषु लोट्, वर्तमाने लट्, भूते लङ्, भविष्यति लृट्। अवगतवन्तः वा? अवगतं, किन्तु तव्यत् अनीय तद् भिन्नं, तत्र मा गच्छतु। भवती विधिलिङ्ग् पृष्टवती, विधिलिङ्ग् अवगतवती वा?
किन्तु भ्रमम् अस्ति। कुत्र भ्रमः इदानीं पञ्चलकाराः लट् लकारः लट् लकारस्य विषये भ्रमः अस्ति वा भवत्याः? न लट् लकारः एकमेकं पृच्छामि आम् अथवा न इति वदतु भवती। अस्तु वा? लट् लकारविषये भ्रमः अस्ति वा? अस्ति अस्ति वा? लट् लकारविषये लट् लकारविषये किम् अस्ति? भ्रमः भ्रमः अस्ति वा? सन्देहः नास्ति। नास्ति। अस्तु, लङ् लकारः भूतकालस्य क्रियापदं तस्य विषये भ्रमः अस्ति वा? लुट् लकारः भविष्यत्कालस्य क्रियापदं भ्रमः अस्ति वा? लोट् लकारः आज्ञाप्रार्थनादिषु भ्रमः अस्ति वा? न। विधिलिङ् लकारः विध्यर्थे संभावनार्थे द्वयमपि भवति। यत्र यत्र एकरीत्या शासनवत् विधिः तत्र भवतु इति तत् करणीयम् इति वदामः। तत् अहम् अधुना तव्यतनीय तस्य प्रयोगं करोमि। तथा भवति चेत् तत्र विधिलिङ् इति वदामः। वयं तु क्रियापदविषये चिन्तयामः। तव्यतनीय तद् भिन्नम्, अनन्तरं चिन्तयामः। विधिलिङ् विध्यर्थे संभावनार्थे। उदाहरणं वृष्टिः भवेत् न जानीमः, संभावना प्रायः भवेत् प्रायः न भवेत्। परन्तु यदा वयं वदामः मम पुत्रः सम्यक् पठेत्, तत्र तु विधिः। सः अन्यत् किमपि मा करोतु, सम्यक् पठतु इति तत्र विधिः। तत्र सो विध्यर्थे संभावनार्थे विधिलिङ्। तत्र भ्रमः अस्ति वा भवत्याः? नास्ति। इदानीम् अहं किम् उक्तवान्, विधिलिङ् लकारः यत्र भवति तद् क्रियापदमस्ति। तस्य स्थाने तव्यत् अनियर् अपि भवितुम् अर्हति इति उक्तवान्। केवलं तत्र कदाचित् न जानामि अत्र कति जनाः कन्नडभाषां जानन्ति इति। अत्र वयं सामान्यतया एतादृशसन्दर्भेषु वदामः मगळगण्ड इत्युक्ते मगळु इत्युक्ते पुत्री, पुत्र्याः पतिः जामाता। पुत्र्याः पतिः इति वक्तुं शक्नुमः अथवा जामाता इति वक्तुं शक्नुमः। द्वयमपि समानमेव। अळिया अल्ल मगळगण्ड इति वदामः। अळिया इत्युक्ते कन्नडभाषायां जामाता इति, मगळगण्ड इत्युक्ते पुत्र्याः पतिः इति अर्थः। सो तथा विधिलिङ् इति क्रियापदं। यदि विधिलिङ् क्रियापदं कदाचित् रूपाणि न जानीमः। इदानीमेव तत्र कुन्वरः उक्तवान्, कुन्वरः अथवा अन्य कोऽपि न स्मरामि कः उक्तवान्, केनचित् उक्तम्, ओ गायति इति क्रियापदं कृष्णमहोदयः पृष्टवान्। गायति इति तत्र किं भवति न जानीमः वयं। गीयते इति भवति। तर्हि प्रायः गातव्यम् इति सुलभं भवति। तत्र मीन् कदाचित् तदपि कष्टं भवेत्, सः भिन्नः विषयः। सो तदर्थमेव तत्तु क्रियापदं नास्ति। तत्रापि तव्यत् भवतु अनियर् भवतु, यथा विधिलिङ्ग् अस्ति समानं तत्रापि विध्यर्थे संभावनार्थे भवति। परन्तु सामान्यतया विध्यर्थे एव तस्य प्रयोगः भवति सामान्यतया। तत्र यदा वयं वदामः तेन गन्तव्यम् इति, तत्र तु प्रायः विध्यर्थे एव वदामः। तव्यतनीय सामान्यतया यद्यपि विधिलिङ्ग् तस्य अर्थे तस्य किं वदामः तस्य उपयोगः भवति। विधिलिङ्ग् इत्युक्ते विध्यर्थे संभावनार्थे इति भवति। अहं चिन्तयामि प्रायः तव्यतनीयं योजयामश्चेत् तत्र तु संभावना नास्ति, विध्यर्थे एव प्रायः भवति इति चिन्तयामि। मयापि किञ्चित् द्रष्टव्यम्, अहं न स्मरामि इदानीं। तत्र कोशं दृष्ट्वा पठित्वा वदामि। अवगतवन्तः किल? तव्यतनीय क्रियापदं नास्ति, विधिलिङ्ग् क्रियापदस्य अर्थं ददाति तावदेव। कर्मण्यर्थे तदपि अस्ति। विधिलिङ्ग् इत्युक्ते किं, कर्तरि रूपमपि भवति, कर्मणि रूप अथवा भावे रूपमपि भवति विधिलिङ्ग् इत्युक्ते। परन्तु तव्यतनीय इत्युक्ते सर्वदा कर्मणि रूपम् अथवा भावे रूपं, कर्तरि रूपं न।
धन्यवादः। सः अपि द्वितीयः भेदः। लिखन्तु भेदद्वयं। प्रथमभेदः कः? विधिलिङ्ग् वर्सस् तव्यत् स्लाश् अनियर्। विधिलिङ्ग् भवति विध्यर्थे ध महाप्राण विध्यर्थे संभावनार्थे च इति तत्र पदत्रयं। विध्यर्थे काम संभावनार्थे च इति विधिलिङ्ग्। तव्यत् स्लाश् अनियर् प्रायः विध्यर्थे इति लिखन्ति। किमर्थम् अहमपि न जानामि, तदर्थमेव। यदा यदा कदापि कश्चित् जनः प्रायः इति वदति तर्हि सः सम्यक् न जानाति इत्येव अर्थः। मीन् सामान्यतया तत्र अन्यथापि प्रायः इत्यस्य प्रयोगं कुर्वन्ति। किमर्थमित्युक्ते निश्चितरूपेण उदाहरणं संस्कृतव्याकरणानुसारं कति धातवः? प्रायः 200 धातवः इति जनाः वदन्ति। किमर्थमित्युक्ते केचन वदन्ति तत्र 200 अधिकधातवः, केचन वदन्ति किञ्चित् न्यूनाः सन्ति इत्यादिकं। केचन धातव कांश्चन धातून् केचन जनाः कांश्चन धातून् केचन न अङ्गीकुर्वन्ति इत्यादिकं। तत्र किञ्चित् मतभेदः भवति। तेन ते किं वदन्ति? प्रायः इति। तत्र तु तत् सम्यक्। यदा मत्सदृशः कोऽपि प्रायः इति वदति चेत् सः सम्यक् न जानाति इत्येव अर्थः। प्रायः विद्यर्थे इति लिखन्तु। तव्यत् अनियर् प्रायः विद्यर्थे। सो विधिलिङ्ग् वाक्यस्य अर्थः विद्यर्थे संभावनार्थे च भवति। तव्यत् स्लाश् अनियर् प्रायः विद्यर्थे भवति इति प्रथमः तत्र भेदः। द्वितीयभेदः भवति विधिलिङ्ग् कर्तरी रूपमपि भवति, कर्मणि स्लाश् भावे रूपमपि भवति तत्र। परन्तु तव्यत् अनियर् केवलं कर्मणि स्लाश् कर्तरूपं नास्ति, केवलं कर्मणि स्लाश् भावे रूपमेव अस्ति। आम् आम् वा? तत्र भवतां करपत्राणि भवन्तः सर्वे करपत्राणि प्राप्तवन्तः वा? आं महोदय। चतुर्थस्थरस्य नो चेत् तत्र ग्रूप् मध्ये सूचयन्तु, अनन्तरं वयं प्रेषयामः। तत्र पेज् 15 पेज् 16 15 16 च पुटद्वये रूपाणि सन्ति। तत्र कर्मणि रूपाणि, भावे रूपाणि इत्युक्ते कर्मणि रूपाणि भावे रूपाणि समानानि। मीन् केवलं सकर्मकः धातु अकर्मकः धातु इति भवति। तव्यत् अनियर् रूपमपि तत्र भवति। एकवारं तद् इदानीं परिशीलयामः, परिशील्य वयं विरमामः। तत्र अस्तु, एतदस्ति। एकः प्रश्नः। कः प्रश्नः? विद्यर्थे किमस्ति? विधिः इत्युक्ते तत्र एकरीत्या तद् कार्यं सः करोतु एव इति। इत्युक्ते विधिः। भवान् करोतु, अन्यत् मा किमपि मा करोतु इति। उदाहरणं मम पत्नी वदति, इदानीं श्वः मया गन्तव्यमस्ति। मया गन्तव्यं मया शिकागो नगरं गन्तव्यमस्ति प्रभाते। शिकागो नगरे अस्मिन् सप्ताहान्ते संस्कृतभारत्याः अखिल अमेरिका तत्र समीक्षागोष्ठी प्रवर्तते तत्र दिनद्वयस्य। शनिवासरे भानुवासरे च। शुक्रवासरे कार्यकारिणी गणस्य मेलनमस्ति। श्वः प्रभाते अहम् इतः शिकागो गच्छामि। मम पत्नी उक्तवती, गमनात् पूर्वं भवतः तत्र मम पुत्री आगच्छति सप्ताहान्ते। अहं तस्याः प्रकोष्ठे एव वर्गम् इदानीं पाठयामि। स उक्तवती, भवान् तु अत्र तत्र सर्वत्र पुस्तकानि योजयति, नोट्स् इत्यादिकं करोति। गमनात् पूर्वं भवान् सर्वं सज्जीकृत्य व्याक्यूमिङ्ग् स्वच्छीकृत्य व्याक्यूमिङ्ग् कृत्वा गच्छतु इति। यदा सा वदति तत्तु शासनं, विधिः, करोतु एव इति।
तो विधि इत्युक्ते तथा विधिः। भवती विधिः इति पदं जानाति वा चन्दा भगिनी? न तो कोशे पश्यतु विधि इत्युक्ते किम् इति। विधिः वि वकारः इकारः ध महाप्राणः इकारः विधिः इति। विधिः इति किं लिङ्गम्? स्त्रीलिङ्गम्। यथा यथा मतिः बुद्धिः प्रगतिः गतिः श्रुतिः स्मृतिः तथा। अस्तु वा? सो वि इति उपसर्गः, धा इति तत्र धातुः, तेन विधिः इति क्रिया पदम्। बहूनि अर्थानि सन्ति। It has many meanings. किम्? विधि। न विधि इत्युक्ते एकमेव एकः एव अर्थः। विधिः इत्युक्ते like a government, like a law of the government. Does the law of the government has many meanings? Okay. No, only one meaning. You have to either do it or not do it. किल? Mean तत्र किमपि government law भवति, विधिः किल तत्र शासनं, तदेव शासनम् इति उक्तवान्. You have to do it इति. You have to do it or you don't have to do it. Does that mean something like that? Don't do it or do it. तत्र केवलं द्विधा एव भवति किल? तत्र कानिचन उदाहरणं ते वदन्ति। किं वदन्ति तत्र उदाहरणं सामान्यं स्वीकुर्मः। वाहनचालनसमये 30 miles इति भवति। If you go above 30 miles, पोलिस् जनः गृह्णाति, चिटिकां ददाति, टिकेट् ददाति। तत्र तु विधिः। तत्र इत्युक्ते you have to go under 30 miles इति। You cannot go beyond 30 miles. अवगतम्? एकः एव अर्थः। विधिः इत्युक्ते तत् कार्यं करणीयमेव इति। मीन् तत्र प्लस् भवेत् इत्युक्ते करोतु इति भवतु मा करोतु इति भवतु। उदाहरणं स्पीड् लिमिट् विषये 30 miles उपरि मा गच्छतु इति अस्ति तत्र विधिः। अथवा उदाहरणं तत्र किं इस्रेल् मध्ये वदन्ति तत्र 18+ जनाः तत्र मैंडेटरी एतद् भवति किल, सैनिकाः भवेयुः इति अस्ति विधिः तत्र। नो एक्सेप्शन् मीन् प्रोडक्ट्स् किमपि तत्र अस्ति, एक्सेप्शन् तत् कुर्वन्ति वा न जानामि, अन्यथा तु तत्र करणीयमेव तेन तथा। अवगतम्? संभावना इत्युक्ते तत्र तु मे, तत्र आङ्ग्लभाषया शुड् इति यदस्ति तद् विधिः। मे इति वदामः तत्तु संभावना। अवगतम्? अवगतम्, धन्यवादः। इतः परं भवन्तः चतुर्थे स्तरे सन्ति। भवत्याः समीपे आप्टे कोशः अस्ति वा? अस्ति, परन्तु कोशे मेथड् मैनर् अपि अर्थः अस्ति। तदपि मेथड् इति। मेथड् इत्युक्ते तस्मिन् प्रकारे एव करणीयमिति। उदाहरणं चायम् इत्युक्ते यु डोण्ट् यूस् काफी पौडर्, चायमेव तत्र योजयति विधिः तत्र। तत्र काफी पौडर् योजयति चेत् चायं न भवति तत्र। सः अपि विधिः, विधानम् इति। विधानं नाम मेथड् इति तत्र। अवगतम्? विधानसभा तद् भिन्नं, तत्रापि शासननिमित्तं। किं भगिनी, ज्योति भगिनी? अत्र विधिः पुल्लिङ्गपदम् इति अस्ति महोदय कोशे। संस्कृतकोशे पुल्लिङ्गपदम् अस्ति। तर्हि पुल्लिङ्गपदमेव तत् स्वीकुर्मः। विधिः परन्तु विधिः अस्ति, विधिः नास्ति अत्र कोशे। विधिः इति तत्र अस्ति। चिन्ता मास्तु, तत्र तस्मिन् विषये बहु कदाचित् अहमपि न जानीयामि। कोशे आप्टे कोशे यः
सः यत् वदति तदेव स्वीकुर्मः। अस्तु, सो विध्यर्थे इत्युक्ते तत् कार्यं करणीयम् अस्ति एव, अथवा कदाचित् किमपि कार्यं न करणीयम्। उदाहरणं बालकः गृहपाठसमये सः न क्रीडेत् इति, सो तत्र न क्रीडेत्, क्रीडां सः मा क्रीडयतु इति, सो तद् विधिः तत्र। अस्तु, आम् आम् अस्तु, तर्हि इदानीं वयं किं कुर्मः, तत्र पुनः पाठ्यक्रमं प्रति गच्छामः। तत्र किम् अस्ति, अत्र अस्ति, द्रष्टुं शक्नुवन्ति वा भवन्तः? आम् सो गच्छति इति अस्ति लट्लकारे कर्तरिप्रयोगे, गम्यते इति कर्मण्यत्वभावे भवति, अनन्तरं विधिलिङ्गरूपं भवति गच्छेत् इति, तस्य एव कर्मणि तव्यत् अथवा नियत् कर्मण्यर्थे भवति अथवा भावे तस्मिन् अर्थे भवति। तत्र तु गन्तव्यं गमनीयम् इति भवति। अस्तु वा? सो तर्हि गच्छेत्, पठेत्, पतेत्, गन्तव्यं, पठितव्यं, पतितव्यं। बालकः गच्छेत्, बालकेन गन्तव्यं। बालकः पठेत् कर्तरिप्रयोगे, बालकेन पठितव्यम्। मीन् भवन्तः विधिलिङ्गरूपं स्वीकृत्य कर्मणि तत्र कर्मणि वा भावे वा वाक्यमपि वक्तुं शक्नुवन्ति। यथा बालकेन गम्येत, बालकेन गन्तव्यं यकृति, दट् इस् 1 to 1 तत्र भवति। बालकः गच्छेत् इति कर्तरि प्रयोगः, बालकेन गन्तव्यम् इति कर्मण्यर्थे भवति। तदर्थमेव भवन्तः किं कर्तुं शक्नुवन्ति, तत्र सेकेण्ड् कालम् अस्ति किल, गम्यते इति, तद् स्वीकृत्य तस्य तत्र तु लट्लकाररूपम् अस्ति गम्यते इति, तत्र विधिलिङ्गरूपं किं भवति, गम्येत। गम्येत। केवलं ये अस्ति किल, शिफ्ट् इट्, तकारस्य अनन्तरम् अस्ति, यकारस्य अनन्तरं तत्र भवतु, तेन गम्येत, पठ्येत, पत्येत, क्रीड्येत, उच्येत, उद्येत, तथा भवति। अस्तु वा? सो तेन किं भवति, बालकेन गम्येत, तव्यत् योजयामश्चेत् गो टु कालम् 4 इदानीं विधिलिङ्ग् मास्तु, गो टु मीन् सत्यम्, इदानीं विधिलिङ्गे एव उक्तवन्तः वयं, परन्तु लट्लकारे कर्मणि रूपं स्वीकृत्य गम्येत, बालकेन गम्येत, बालकेन गन्तव्यं, बालकेन पठ्येत, बालकेन पठितव्यं। वदन्तु। बालकेन पत्येत, बालकेन पठ्येत, पठितव्यं, पठनीयं, बालकेन पठनीयं, बालकेन पत्येत, बालकेन पतितव्यं, पतितव्यं। अनिर्न आवश्यकं, केवलं तव्यत्। लुक् अट् कालम् 2 and कालम् 4। कालम् 2 मध्ये तु तत्र लट्लकारे अस्ति, विधिलिङ्ग् लकारे वदन्तु, रूपं स्वीकृत्य अनन्तरं तव्यत् वाक्यं वदन्तु। अस्तु वा? बालकेन, बालकेन इति। क्रीड्यते वदन्तु। बालकेन क्रीड्येत, बालकेन क्रीडितव्यं, क्रीड्यते, उच्यते, उच्येत, बालकेन उच्येत, बालकेन वदितव्यं, वक्तव्यं, वक्तव्यं, बालकेन पीयेत, बालकेन पातव्यं, इति धातुः तत्र। अस्तु वा? लिख्यते, बालकेन लिख्येत, बालकेन लेखितव्यं, हस्यते, बालकेन हस्येत,
बालकेन हसितव्यम् हसितव्यम्। अस्तु वा? इदानीं नीयते इति क्रियापदमस्ति। नीयते नीयते इति। अस्तु वा? तत्र एकक्षणं। नीयते इति क्रियापदमस्ति। अत्र किं कुर्मः वयम्? एतावत्पर्यन्तं केवलं पदद्वयम् उक्तवन्तः। तत्र नीयते इति क्रियापदं, नी इति धातुः, सकर्मकधातुः, वयं तत्र कर्मपदमपि योजयामः। उदाहरणं जनकः, जनकः पिता मास्तु, जनकः, जनकः पुत्रीं शालां नयति इति क्रिया वाक्यम्। इदानीं तदेव वाक्यं भवन्तः कर्मणि कर्मण्यर्थे वदन्तु। जनकेन पुत्र्या पुत्री शाला शालां अत्र किम् अस्ति? शाला नी इति धातुः सकर्मकधातुः, परन्तु द्विकर्मकः। द्विकर्मकः इत्युक्ते कर्मपदद्वयं भवितुम् अर्हति। यदा तथा भवति तदा एकं कर्मपदं प्रधानं भवति, अन्यत् कर्मपदं गौणं भवति। गौणं नाम तद् अन्यस्यां विभक्त्यां भवितुम् अर्हति तद्। अत्र यदा तथा भवति तदा यदा कर्मणि प्रयोगे वयं वदामः केवलम् एकस्य एव प्रधानस्य कर्मपदस्य एव परिवर्तनं भवति, अन्यत् कर्मपदं तथैव तिष्ठति। उदाहरणं जनकः पुत्रीं शालां नयति इति अस्ति चेत् तत्र पुत्री प्रधान भवति। तत्र शाला इति यदस्ति, शालामिति तत्र द्वितीया विभक्तिः भवितुम् अर्हति, अथवा तत्र शाला शालायै इति चतुर्थी अपि भवितुम् अर्हति तत्र। सो तदर्थमेव तत्र गौणं भवति। तेन वयं किं वदामः? जनकः पुत्रीं शालां नयति, जनकेन पुत्री शालां नीयते इति। शालाम् इति तथैव तिष्ठति। इट् बिकम्स् ए मसाला तत्र। गौणं यद् भवति कर्मपदं, गौणकर्मपदं मसाला पदं भवति। तेन जनकः पुत्रीं नयति, क्षम्यतां, जनकः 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 पुत्रीं नयति, जनकेन पुत्री नीयते इति। सो परन्तु तत्र विधिलिङ्ग् योजयामः। नयेत् इत्युक्ते गृहे माता शासनं करोति, जनकः एव नयति इति। तत्र यदि तथा भवति, जनकः पुत्रीं नयेत् इति भवति। कर्मणि वाक्यं जनकेन पुत्री नयेत इति नीयेत, क्षम्यतां, नीयेत इति भवति। अस्तु, सो एवं तत्र भवन्तः किं कुर्वन्तु अस्मिन् सप्ताहे? तत्र इदानीं यथा वयम् अभ्यासं कृतवन्तः तथा पेज् 15 पेज् 16 तत्र पेज् द्वयमपि दृष्ट्वा तत्र एकं वाक्यं, तत्र वाक्यं नाम तत्र कर्मपदं सकर्मकधातुः अस्ति चेत् कर्मपदं भवतु, अकर्मकः अस्ति चेत् चिन्ता नास्ति। तत्र पदद्वयमेव भवितुम् अर्हति, चिन्ता नास्ति। परन्तु तत्र किञ्चित् भवतामपि अभ्यासः भवतु इति कृत्वा अन्यत् किमपि पदम्, उदाहरणं गृहे अथवा अन्यत् किमपि, कुत्र कदा इति प्रश्नाः सन्ति किल, कथम् इत्यादि, तृतीयविभक्तिः, तृतीयविभक्त्यन्तरूपं, चतुर्थविभक्त्यन्तरूपं, पञ्चमविभक्त्यन्तरूपं, किमपि अन्यविभक्त्यन्तरूपं तत्र योजयित्वा एकं वाक्यं भवन्तः कर्तरिप्रयोगे अथवा भावे क्षम्यतां, कर्तरिप्रयोगे वाक्यं कुर्वन्तु, सकर्मकधातुः अथवा अकर्मकधातुः, अनन्तरं परिवर्तनं कुर्वन्तु। यदा तथा कुर्वन्ति आरम्भे लट् लकारे कुर्वन्तु, तेन सुलभं भवति भवतां। उदाहरणं
बालकः पुस्तकं पठति, बालकः पुस्तकं पठेत्, तत्र परिवर्तनं कुर्वन्तु, तेन परिवर्तनं कुर्वन्तु। बालकेन पुस्तकं पठ्यते, लट्लकारे, बालकेन पुस्तकं पठ्येत, पठेत् पठ्येत इति। तदेव स्वीकृत्य, इत्युक्ते कर्मणि वाक्यं यदस्ति विधिलिङ्ग् लकारे तदेव वाक्यं स्वीकृत्य तत्र तव्यत् अथवा अनीयर् योजयन्तु। बालकेन पुस्तकं पठितव्यं, बालकेन पुस्तकं पठनीयम्। अवगतवन्तः वा? आम्। सो एवं तत्र आहत्य कति वाक्यानि, एकं क्रियापदमिति चिन्तयामः। कति क्रियापदानि, कति वाक्यानि? पञ्च। षड् वाक्यानि। ओ तव्यत् बालकः पुस्तकं पठति, बालकः पुस्तकं पठेत्, अनन्तरं बालकः पुस्तकं पठति तस्य प्रयोगपरिवर्तनं, कर्मणि प्रयोगपरिवर्तनं। बालकेन पुस्तकं पठ्यते, इदानीं विधिलिङ्ग्, बालकः पुस्तकं पठेत् तस्य विधिलिङ्ग् लकारे यदस्ति तस्य प्रयोगपरिवर्तनं, बालकेन पुस्तकं पठ्येत। इदानीं चतुर्थं वाक्यं यदस्ति तद् वाक्यं स्वीकृत्य किमर्थं कर्मणि अर्थे अस्ति तद् ततः विधिलिङ्ग् रूपं ततः निष्कास्य पठ्येत इति, तत्र तव्यत् अनीयर् योजयन्तु वाक्यद्वयं। बालकेन पुस्तकं पठितव्यं, बालकेन पुस्तकं पठनीयम् इति, एवं षड् वाक्यानि। अवगतम्? सो सकर्मक धातूनां तथा पञ्चक्रियापदानि, 5 times 6 कति वाक्यानि? 30 वाक्यानि। तथैव अकर्मकधातूनां 5 वाक्यानि, तत्रापि 30 वाक्यानि। एतद् वाक्यानि भवन्तः मा लिखन्तु, प्रथमं वदन्तु अनन्तरं लिखन्तु। सामान्यतया वयं किं कुर्मः, लिखामः अनन्तरं वदामः, तेन एफेक्ट् इस् 50% लेस्। प्रथमं वदन्तु, किमर्थमित्युक्ते अत्र भवतु, अत्र प्रथमम्, अनन्तरम् अत्र भवति, अत्र भवति, अत्र भवति, अनन्तरम् अत्र सुलभतया भवति नोट् पुस्तके, लेखनपुस्तके। आम्, अस्तु, तदेव तव्यतनेन विषये अवगतवन्तः किल? केवलं तत्र बालकेन पुस्तकं पठ्येत इति यदस्ति तदेव वाक्यं, तत्र तु क्रियापदमस्ति, विधिलिङ्ग् लकारस्य क्रियापदं, तद् स्थाने वयं तव्यत् अथवा अनीयर् योजयामः, तावदेव। तव्यत् अनीयर् नाम तदेव, तव्यत् ईक्वल्स् अनीयर्। बालकेन पुस्तकं पठितव्यं, बालकेन पुस्तकं पठनीयम्। अवगतवन्तः वा? तर्हि अत्र विरमामः। क्षम्यताम्, अद्य किञ्चित् विलम्बेन वर्गस्य आरम्भः कृतः, मया अपि इतोपि बहूनि कार्याणि सन्ति गन्तव्यं। तर्हि मङ्गलश्लोकम् उक्त्वा समापयामः, अस्तु वा? तर्हि विमला भगिनी, सर्वे भवन्तु सुखिनः इति भवती जानाति वा? मङ्गलश्लोकं म्यूट् मध्ये अस्ति, भवती अन्म्यूट् करोतु, वदतु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सम्यक्, चित्रं स्वीकुर्मः सर्वे। अत्र कैमरा पश्यन्तु। नीरज महोदय शक्यते चेत् आन् करोतु, कृष्ण महोदय च। स्वीकुर्मः। अस्तु, कृष्ण महोदय अपि आगतवान्। अस्तु, सर्वे कैमरा पश्यन्तु, हसन्तु। सम्यक्, तर्हि अग्रिमसप्ताहे वयं मिलामः। अहं यथा पुनः पुनः वदामि, भवद्भिः अभ्यासः करणीयः, अभ्यासः करणीयः। इदानीं तदेव वाक्यं भवन्तः विधिलिङ्ग् लकारे वदन्तु, अभ्यासः करणीयः। अभ्यासः
कुर्यात् वदामि भवद्भिः अभ्यासः करणीयः। इदानीं तदेव वाक्यं भवन्तः लट् लकारे कर्मणि प्रयोगे कर्तरिप्रयोगे वदन्तु। भवान् अभ्यासं भवन्तः अभ्यासं कुर्वन्तु कुर्वन्तु करणीयमिति अस्ति, कुर्वन्तु न कुर्युः कुर्युः इति, कुर्यात् कुर्युः बहुवचने। अवगतम्? अहं किम् उक्तवान्? तव्यतनिर्नाम विधिलिङ्ग्। विधिलिङ्ग् तत्र योजनीयं। भवन्तः अभ्यासं कुर्युः विधिः। तत्र का पृष्टवती? चन्दा भगिनी। यू हैव टू डू इट, चन्दा भगिनी। You can't say, oh, I don't know, I can't do it, didn't have time. No, it won't work. Vidhiling nama, all these excuses that you give doesn't work. Avagatam? Dog ate my homework is not in Vidhiling. Vidhiling doesn't accept it. Avagatam? Tadeva Vidhiling lakaraha. Sahaiva Vidhiling lakaraha. Dog ate my homework iti कारणं यत्र न भवति सः एव विधिलिङ्ग् लकारः इति चिन्तयन्तु, तत् पर्याप्तम्। अवगतम्? अस्तु, गच्छामः। शुभरात्रिः।